सन्देहाः भवन्ति प्रष्टुं शक्नुवन्ति भवन्तः। महोदय, बहुव्रीहि समासः पाठः अभवत् खलु? समाप्तः। समाप्तः। एकः सन्देहः तत्र पुटसङ्ख्या 724 146 तत् पठामः, तत्र इतोपि अभ्यासः नाभवत्। तच्च अभ्यासं वयं करिष्यामः। अभ्यासं कियत्पर्यन्तं कृतवन्तः? प्रायः 145 इति चिन्तयामि अहं। सत्यं वा? आम् महोदय। 146 अस्माभिः इदानीं करणीयमस्ति, तत् करिष्यामः। आम् महोदय। प्रार्थनां कुर्मः। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरं। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं। संस्कृतस्य सदा भक्तो, वन्दे संस्कृतमातरं। संस्कृतस्य कृते जीवन्, संस्कृतस्य कृते यजन्, आत्मानमाहुतं मन्ये, वन्दे संस्कृतमातरं। वन्दे संस्कृतमातरम्। सुप्रभातं, शुभसायं। पुटसङ्ख्या अस्ति नमस्कारः, स्वागतं। 146 षट्चत्वारिंशत् अधिकशतं, चतुर्दशपाठः, सप्तमः अभ्यासः। अत्र पेटिकायां कतिचन पदानि सन्ति, अधः चित्राणि अपि सन्ति। एतानि चित्राणि किमर्थम् इत्युक्ते अर्धदृष्ट्या चित्राणि सन्ति। उपरि पदानि सन्ति, पदद्वारा यः अर्थः अस्माकं बुद्धौ आगच्छति तत् चित्रमस्ति। नाम उभयपदार्थप्रधानः वा, अन्यपदार्थप्रधानः वा, पूर्वपदार्थप्रधानः वा, एतत् निर्णयम् अर्थदृष्ट्या वयं कर्तुं शक्नुमः। इदानीं सूर्योदयः इति प्रथमं पदं। तत्र सूर्यः अपि दृश्यते, किरणाः अपि दृश्यन्ते। इदानीं सूर्योदयशब्देन कस्य स्मरणं भवति? सूर्यास्तमयस्य स्मरणं भवति वा, मध्याह्नसूर्यस्य स्मरणं भवति वा? मध्याह्नसूर्यस्य स्मरणं भवति। न भवति खलु। सूर्योदयः पदम् उदयस्य प्रातःकाले उदयसमये सूर्यस्य यः उदयः जायमानः अस्ति, उदयस्य स्मरणं भवति। प्रभातवेला तत्र केवलं सूर्यः एव न, प्रकाशः आगच्छति, पक्षिणां कलवरः भवति, सर्वत्र प्रशान्तवातावरणं भवति। एतत् सर्वमपि अस्माकं बुद्धौ आगच्छति। अतः उदयकालस्य स्मरणं भवति अस्माकम्। अतः वयं वदामः सूर्योदयः इति पदेन उदयस्य स्मरणं, न तु सूर्यस्य। न केवलं सूर्यस्य, सूर्यस्यापि भवति। सूर्येण सह प्रातःकालवातावरणस्यापि बुद्धौ स्मरणं भवति। अतः उत्तरपदार्थप्रधानः बहुव्रीहि समासः। एवमेव अन्यानि अपि चित्राणि दृष्ट्वा उपरि पदानि सन्ति, तानि पदानि वयं पश्यामः। द्वितीयं पदं किमस्ति? गजाननः। एतस्य पदस्य पूर्वपदं किं? गजः। गजस्य स्मरणम् आगच्छति वा? न। आननम् इत्युक्ते मुखं, मुखस्य, अस्माकं मुखस्य स्मरणं भवति वा? न। गजस्य मुखं यथा भवति तादृशमुखवान् यः गणेशः, तस्य स्मरणं भवति। नाम गजस्य वा मुखस्य वा स्मरणं न भवति, अन्यपदस्य बहुव्रीहिसमासस्य अन्यपदार्थप्रधानत्वात् बहुव्रीहिसमासस्य अर्थः स्मरणे आगच्छति। तस्य विग्रहवाक्यं वदामि, जागरूकतया शृणोतु। गजस्य आननम् इव आननं यस्य सः गजाननः। बहुव्रीहिसमासः। कीदृशबहुव्रीहिसमासः? व्यधिकरणबहुव्रीहिसमासः। उपमानपूर्वपदकर्मधारयसमासः। उपमानं पूर्वमस्ति। गजस्य मुखम् इव मुखम् इति अस्ति। तत्र क्षम्यतां, तत्र वयं समानाधिकरणं व्यधिकरणमेव पठितवन्तः। वस्तुतः एतद् उपमानपूर्वपदबहुव्रीहिसमासः इति वदामः वयम्। उपमानम् अत्र अस्ति, किन्तु महोदय गजः इव आननं यस्य सः।
न गजः इव आननम् इत्युक्ते गजः इव आननमिति न वक्तव्यं, गजस्य आननम् इव आननमिति वक्तव्यं. ఏనుగు వంటి ముఖం కలవాడు కాదు, ఏనుగు ముఖము వంటి ముఖము కలవాడు ఇది విగ్రహవాక్యం. ద్వయోः मध्ये भेदं वदामि. गजे मुखमपि भवति, पादाः अपि भवन्ति, पुच्छमपि सर्वमपि भवति, किन्तु तुलना कस्य अस्ति? केवलम् आननमुखस्यैव अस्ति. अतः विग्रहवाक्यं गजस्य आननम् इव आननं यस्य इति विग्रहवाक्यं वक्तव्यम्. अन्यथा किं भवति? गजः इव आननम् इत्युक्ते अर्थः भिन्नः आगच्छति. ఏనుగు వంటి ముఖము కలవాడు ఇది న వక్తవ్యం, ఏనుగు ముఖము వంటి ముఖము కలవాడు ఇది వక్తవ్యం. सम्यक्? धन्यवादः. अस्तु. अनन्तरं द्वितीयचित्रस्य नाम विग्रहवाक्यं पदं किं? समस्तपदं कुक्कुटमयूर्यौ. अत्र कुक्कुटशब्दः पुंलिङ्गे अस्ति, मयूरीशब्दः स्त्रीलिङ्गे अस्ति. द्वितीयशब्दस्य स्त्रीलिङ्गस्य एव रूपं स्वीकृत्य मयूरी मयूर्यौ इति रूपं भवति. कुक्कुटमयूर्यौ. कः समासः? इतरेतरद्वन्द्वसमासः. तृतीयं चित्रं तस्य पदं किम्? नरसिंहः. नकुलम् इत्युक्ते मुङ्गीत, अहि इत्युक्ते सर्पः. अनयोः समाहारः अहिनकुलं समाहारद्वन्द्वसमासः. अनन्तरं नरसिंहः. विग्रहवाक्यं कथं? नरः सिंहः इव. उपमान उत्तर कर्मधारय समासः. कर्मधारे अपि पुनः भेदः अस्ति. कः? उपमान उत्तरपद उपमान उत्तरपद कर्मधारय. सिंहः उत्तरपदे अस्ति, अतः उपमान सिंह उत्तरपद. पञ्चमं महोदय, वदतु. पुरुषव्याघ्रः तत् तु उपमानोत्तरपद कर्मधारयः. यत्र उपमानोत्तरकर्मधारयः अस्ति तत्र उपमानं तु साक्षात् न भवति, उपमेये न विद्यति. सत्यं. व्याघ्रः पुरुषवपुषि नास्ति, किन्तु नरसिंहः अत्र सिंहः वपुः अपि नरवपुषि अस्ति. तर्हि विग्रहवाक्यं तुलना तत्र नास्ति. सम्यक्. तर्हि विग्रहवाक्यं कथं भवति इति भवतः भावः? मया न ज्ञातम्. एतादृशसन्दर्भे नरः च असौ सिंहः इत्यपि एकः विग्रहः भवितुमर्हति. नरः एव सिंहः अपि अस्ति एषः. नरः च असौ इत्युक्ते एषः सिंहः इति पदं भवति. अयमेव नरः अयमेव सिंहः इति विशेषण उभयपदकर्मधारयः इत्यपि अस्ति. अस्यैव विशेषणं, नरत्वमपि विशेषणं सिंहत्वमपि विशेषणमिति एकः समासः अस्ति. विशेषण उभयपदकर्मधारयः. महोदयस्य भावम् अवगतवन्तः इति मन्ये. पुरुषव्याघ्रः इति पदे मनुष्यः अस्ति. मनुष्यः धीरस्वभावी अथवा क्रूरस्वभावी इति गुणाः, వ్యాఘ్రస్య గుణాన్ని అత్ర వయం ఆపాదయామः. పులి యొక్క గుణాలను మనం ఇంతనిలో ఆరోపిస్తున్నాం. సాక్షాత్ పులి లక్షణాలు ఇందులో లేవు ఈయన మొహంలో కానీ ఎక్కడ కూడా. అతः పురుష వ్యాఘ్రः ఇది పోలిక. పురుషः వ్యాఘ్ర సదృశः పురుష వ్యాఘ్రः. किन्तु अत्र सिंहगुणः अपि मुखे अस्ति, नरगुणाः शरीरे सन्ति. अतः अत्र विग्रहवाक्यं भवति नरः च असौ सिंहः इति पदे गुणानाम् आपादनं नास्ति. नरः अपि अस्ति एषः, सिंहोऽपि अस्ति इति कारणेन एतत् विशेषण उभयपदकर्मधारयः इति वयं वक्तुं शक्नुमः. स्पष्टं?
महोदय आ, नरश्च असौ सिंहश्च इति स्वीकृतं चेत् आ, नरः भवति सिंहः अपि भवति। नरः भवति चेत् सः न वध्यः, आ, सिंहः भवति चेदपि मृग इति कृत्वा सः न वध्यः, आ, किन्तु नरसिंहः वध्यः एव। स न नरं न मानुषम् इति भागवते निर्वचनम्। आ, आ, अत्यद्भुत रूपम् उद्वहन् स्तम्भे सभायां न मृगं न मानुषम्। सः मृगः अपि नास्ति मनुष्यः अपि नास्ति। मृगः अस्ति चेत् न वध्यः, नरः अस्ति चेदपि वरं प्राप्तः इति कृत्वा वरवशात् सः न वध्यः भवति, मारयितुं समर्थः न शक्नोति, न शक्नोति। नास्ति। अतः भागवते एवं लिखितं न मृगं न मानुषम्। कथं विग्रहवाक्यं साधयामः? तदेव उक्तवान् खलु, नरः च असौ मृगः, सोऽपि नरोऽपि अस्ति मृगोऽपि अस्ति, गुणद्वयमपि अस्ति, न केवलं नरः न केवलं मृगः खलु, मृगलक्षणानि अपि सन्ति मनुष्यलक्षणानि अपि सन्ति। अयं न नरः न वा मृगः, नरोऽपि अस्ति मृगोऽपि अस्ति, लक्षणद्वयमस्ति इति कारणेन सः तं मारयितुं शक्नोति इति अर्थः। तर्हि विशेषण उभयपदकर्मधारः। नरमपि नरत्वमपि विशेषणं सिंहत्वमपि अत्र विशेषणमेव भवति, द्वयमपि। विशेषण कर्मधारये विशेष्य पदस्य नाम अपि भवति। न अनिवार्यं नास्ति, समासे पदद्वयं भवति खलु, पदद्वयमपि भगवतः विष्णोः एव विशेषणमस्ति। नररूपमपि प्राप्तवान् सिंहरूपमपि प्राप्तवान् अस्ति, सः विष्णुः। अयं नरसिंहः इत्युक्ते नरत्वमपि अस्ति सिंहत्वमपि अस्ति, विष्णोः पर्यायपदत्वेन स्वीकरणीयमस्ति। धन्यवादः महोदय। भगिनी कापि प्रश्नं पृच्छति? మహోదయ, ఈ నరసింహ అనేది సంభావన పూర్వపద సంభావన అని పెట్టవచ్చా మహోదయ? न संभावना भवति चेत् पुनः మహోదయस्य ప్రశ్నः ఆగచ్చతి. మనుష్యుడు మృగము చంపడానికి కుదరదు హిరణ్యకశిపుణ్ణి. మనుష్యుడిని మనం తీసుకొని నరహ ఏవ సింహః అన్నప్పుడు సింహానికి విశేషం అవుతుంది, అప్పుడు కూడా చంపడానికి కుదరదు. అదే నరాన్ని మనం తీసుకున్నాం అనుకోండి, సింహः ఏవ నరः इति तत्रापि नरत्वं विशेष्यं भवति, तदानीमपि मारयितुं न शक्नोति। अतः नरः अपि विशेषणं, सिंहः अपि तस्य विशेषणत्वेन स्वीक्रियते। नरः च असौ सिंहः इति भावः। अस्तु अस्तु। अग्रे पञ्चमस्य किमस्ति नाम समासः किं भवति? उपनदी। वस्तुतः उपनदम् इति लेखनीयं, तत्र उपनदी इति अस्ति, उपनदम् इति परिष्कुर्वन्तु सर्वेपि। अत्र नद्याः समीपे यत् मन्दिरमस्ति, मन्दिरस्य समीपे यत् स्थानमस्ति तत् स्वीक्रियते उपनदम् इति। नदी नास्ति, समीपे विद्यमानमन्दिरं स्वीक्रियते, अतः पूर्वपदप्रधानः अव्ययीभावसमासः उपनदम् इति स्वीकरणीयम्। अग्रे षष्ठं कृष्णार्जुनौ कः समासः? इतरेतरद्वन्द्वः। सप्तमं पार्वती परमेश्वरौ इतरेतरद्वन्द्वः। सम्यक्। अष्टमं रामायणकाव्यं। विग्रहवाक्यं रामायणम् इति काव्यं। रामायणम् इति काव्यं, पार्वती परमेश्वरौ संभावनापूर्वक। रामायणकाव्यम् इति कः समासः? कर्मधारय समासः। संभावनापूर्वपद पूर्वपदकर्मधारय। इदानीं महोदय, वदतु वैष्णवी। अत्र अहि नकुलः अस्ति खलु महोदय, तत्र समाहारद्वन्द्वः इति वक्तं, किन्तु शत्रुत्वम् अस्ति अतः एव वा महोदय? कथं महोदय? येषां शरीराङ्गाणामपि समाहारद्वन्द्वः भवति।
पाणिपादम् इत्यादीनि परस्परं येषां शत्रुत्वं नित्यमस्ति तत्रापि समाहारद्वन्द्वः सङ्गीतवाद्यानि यानि सन्ति तत्रापि समाहारद्वन्द्वः भवति इति नियमः तत्र द्वन्द्वसमासस्य नियमेषु अस्ति सः विषयः सेनायाः विभागः सर्पनकुलयोः सर्वदा शाश्वतविरोधः अस्ति इति कृत्वा तत् समाहारद्वन्द्वः चतुर्दशपाठे अष्टमः अभ्यासः अत्र बहूनि पदानि सन्ति एकैकं पदं स्वीकृत्य कस्मिन् भवति इति चिन्तयामः उपनगरं कुत्र आगच्छति अव्ययीभावसमासः विशालाक्षी बहुव्रीहि समासः एकोनः बहुव्रीहि एकेन तृतीयतत्पुरुषः तृतीयतत्पुरुषः अस्ति खलु एकेन मुखकमलं मुखं कमलम् कमलम् इव सम्यक् पञ्चवटी समाहारद्विगुः इति वदामः समाहारद्विगुः समाहारद्विगोः किं भवति इत्युक्ते स्त्रीलिङ्गत्वम् ईकारान्तत्वं च आगच्छति सः विशेषः समाहारद्वन्द्वस्य अतः अष्टाध्यायी पञ्चवटी सम्यक् अग्रिमम् आयुरारोग्य ऐश्वर्याणि इतरेतरद्वन्द्व आयुः आरोग्यम् ऐश्वर्यं च आयुरारोग्य ऐश्वर्याणि इति इतरेतरद्वन्द्वसमासः मृगलोचना बहुर्वीहि विग्रहवाक्यं बहुर्वीहि मृगस्य लोचनम् इव लोचनं यस्याः सा किञ्चित् परिष्कारः अस्ति लोचनम् एकं न भवति द्वयं भवति लोचने मृगस्य लोचनम् इव लोचने इव लोचने यस्य सः महाबलः यस्य सः वస్తుందా यस्याः सा వస్తుంది यस्याः सा स्त्रीलिङ्गे महोदय एकवारं ఒకసారి చెప్పండి మళ్ళీ మృగలోచన मृगस्य लोचने द्विवचनं जीव लोचने यस्याः सा लेडी వంటి కన్నులు లేడీ కన్నుల వంటి కన్నులు కలది ఇది విగ్రహవాక్యం మృగస్య लोचने जीव लोचने यस्याः सा महाबलः विग्रहवाक्यं कथं बलं नपुंसकलिङ्गे महत् बलं यस्य सः महाबलः अधिकारी भयम् पंचमी तत्पुरुष समासः మహోదయ ఇప్పుడు మృగస్య లోచనే అన్ని సమాసం చేసేసి మృగలోచనే ఇవ లోచనే యస్యాహ సా అని పెట్టేయచ్చా మృగస్య లోచనే ఇవ లోచనే యస్యాహ సా మృగలోచన భవతి బహువ్రీహి సమాసः అలా అంటే మృగస్య లోచనే రెండు కలిపేసి మృగలోచనే ఇవ లోచనే యస్యాహ సా शक्यते चिन्ता नास्ति वस्तुतः समस्या नास्ति मृगलोचने इव लोचने अपि चिन्ता नास्ति मृगस्य लोचने इव लोचने इत्यपि समस्या नास्ति सर विशालाक्षी అంటే విశాలే అక్షి యస్యాహ सा అనేనా అక్షిణి इति वक्तव्यम् अक्षिणी अक्षीणि इति रूपम् ओके सर महोदय अधिकारी भयं पुनरेकवारं विग्रहवाक्यम् अधिकारिणः भयम् अधिकारी भयम् अधिकारिणः इत्यत्र पञ्चमी विभक्तिः अस्ति पञ्चमी षष्ठी रूप अपि द्वयमपि समानमस्ति किन्तु षष्ठी तत्पुरुषः न पञ्चमी तत्पुरुषसमासः स्वयम् अधिकारी यः भयं प्राप्नोति यदि भयं प्राप्नोति तदपि अधिकारी भयं भवति तत्र षष्ठी तत्पुरुषः भवितुमर्हति किन्तु अधिकारी कारणं नास्ति
సంబంధేపి భవితుమర్హతి. అంటే స్వయంగా అధికారే భయపడుతున్నట్లయితే ఆ భయాన్ని అధికారి భయం అని షష్ఠీ తత్పురుష చెప్పుకోవచ్చు. కానీ అక్కడ అధికారి కారణం కాదు. ఎక్కడైతే అధికారి కారణం అవుతాడో అది పంచమీ తత్పురుష సమాసం. అధికారి యొక్క భయం అన్నప్పుడు అది షష్ఠీ తత్పురుష సమాసం. అనయోः मध्ये भेदः. షష్ఠీ अपि సంభవతి, నాసీతి न, किन्तु अर्थः भिन्नः भवति. स्पष्टं वा? आम् महोदय. इदानीम् अत्र भयकारणं यत्र अस्ति हेत्वर्थे पञ्चमी तत्पुरुषसमासः इति स्वीकुर्मः. ग्रामगतः, ग्रामं गतः, ग्रामं द्वितीय तत्पुरुष समासः. कः समासः? द्वितीय तत्पुरुष. अष्टाध्यायी, स्थानाम् अध्यायानां समाहारः. इदानीं समासं नाम उक्त्वा गच्छामः. विग्रहवाक्यं यत्र वक्तव्यं तत्र अहं वदामि. तरुलते, तरुः लता च, द्वन्द्वसमासः. तरुः च लता च. समास नाम वदामः. ఇతరేతరద్వంద్వ. इतरेतर ద్వంద్వ. ఇప్పుడు 20 మంది ఉన్నారు, 20 మంది ఇతరేతర ద్వంద్వం అని చెప్తే కష్టమవుతుంది. ఒకరిద్దరు చెప్పగానే మిగతా వారం ఆగుదాం. వినాలి కదా, ఎదుటివారు చెప్పేది వినట్లేదు, అది సమస్య ఇక్కడ. ఎదుటివారు తప్పు చెప్పినా రైట్ చెప్పినా మనం వినకుండా మన ధోరణిలో వెళ్ళిపోతున్నాము. ద్వితీయः శ్రోతవ్యం, శ్రుత్వా వక్తవ్యం ఇది నివేదన. ప్రథమం समासनाम वदामः. यत्र अपेक्षमस्ति तत्र वयं विग्रहवाक्यमपि चिन्तयामः. तरुलते इत्युक्ते तरुः च लता च तरुलते द्वन्द्वसमासः. चतुर्युगं समासनाम वक्तव्यं. द्विगुसमासः. द्विगुसमासः सम्यक्. कृष्णसर्पः, कर्मधारय समासः, विशेषण पूर्वपदकर्मधारय. महोदय, कृष्णसर्पः विग्रहवाक्यं कथं? कृष्णः असौ सर्पः, नल्लनि पामु इत्यर्थः. कृष्णसर्पः इत्युक्ते कृष्णः वर्णः. किन्तु कृष्णसर्पः वर्णस्य कारणेन तु कृष्णसर्पः नास्ति खलु. कृष्णसर्पः एक सर्प जाति. सत्यं, किन्तु इदानीं लोके कृष्णसर्पः इति जातिविशेषणत्वेन वयं स्वीकुर्मः. नागपामु इत्यर्थे. वस्तुतः कृष्णसर्पस्य अर्थः अस्ति यः तज्जातौ नागपामुలలో నల్లని పాములు ఏది ఉందో దానికే కృష్ణసర్పము అని పేరు. आरम्भे अनन्तरं तत् किं भवति, भिन्न अर्थेषु आगच्छति. उदाहरणं वदामि. तैलम् इत्यस्य अर्थः कः? तैलम् इत्युक्ते कः अर्थः? ఆయిల్, నూనె. తిలం నుంచి వచ్చేది తైలం. तिलम् इत्युक्ते नुव्वुलु. तिलात् भवं तैलम् इति व्युत्पत्त्यर्थः. किन्तु अग्रे वयं तैलान्यमपि तैलमिति योजयामः. वस्तुतः तैलम् इत्युक्ते तिलात् भवम् इत्य, तिलेभ्यः भवं तैलम् इत्येव अर्थः. अग्रिमकाले किं भवति, सः शब्दः अन्येषु अर्थेषु निश्चितं भवति. कृष्णसर्पः इत्युक्ते जातिविशेषणमिति स्वीकुर्मः. वस्तुतः तज्जातौ अपि भिन्न श्रेण्यः सन्ति. कृष्णवर्णेपि सर्पाः भवन्ति, सामान्यवर्णेपि सर्पाः भवन्ति. अतः यः कृष्णवर्णीयः सर्पः अस्ति तस्यैव अर्थदृष्ट्या कृष्णसर्पः इति प्रसिद्धं. प्रान्तानुसारं तद् भिन्नार्थे प्रसिद्धं भवति. మన తెలుగు ఆంధ్రాలో తాచులు, నల్ల తాచు పాములన్నింటినీ కూడా కృష్ణసర్పం అని అంటాము, కానీ అది కరెక్ట్ కాదు. కృష్ణసర్పः ఇత్युक्ते నల్ల త్రాచుని మాత్రమే కృష్ణసర్పం అనాలి. త్రాచు सर्पः इति अर्थः. धन्यवादः. राजपुरुषः तत्र किं भवति विग्रह समासः? षष्ठी पुरुषः. षष्ठी तत्पुरुष समासः. राज्ञः पुरुषः. षष्ठी तत्पुरुष समासः. लम्बकर्णः बहुव्रीहि. लम्बकर्णौ यस्य सः लम्बकर्णः बहुव्रीहि समासः. हरिहरौ. महोदय एकवारं विग्रहवाक्यं महोदय. लम्बकर्णः लम्बौ कर्णौ यस्य
సహ లంబకర్ణ. విశాలమైనటువంటి పొడగాటి వెడల్పాటి చెవులు కలిగిన వ్యక్తి. లంబకర్ణ గణేశ. గణేశः. హరిహరౌ. హరి హరిశ్చ హరిశ్చ హరి హరి ఇతరేతర ద్వంద్వ. ఇతరేతర ద్వంద్వ సమాస. బ్రహ్మ విష్ణు మహేశ్వరాః. ఇతరేతర ద్వంద్వ. పురుషసింహః. విశేషణ ఉపమాన ఉత్తరపద కర్మధారయः. उत्तरपद कर्मधारय. अत्र नरसिंहः नास्ति, एषः पुरुषसिंहः. पुरुषः सिंह इव इति. महर्षिः विशेषणपूर्वपद कर्मधारय समासः. त्रिभुवनं द्विगु समासः. यथा विधि. विधिम् अनतिक्रम्य यथाविधि इति अव्ययीभावसमासः. निर्विघ्नम्. अव्ययीभाव. विघ्नानाम् अभावः. अभावः. निर्विघ्नम् इति अव्ययीभावसमासः. समीचीनं. सम्यक् अभ्यासं कृतवन्तः सर्वेपि. ये न कृतवन्तः इदानीं ज्ञातवन्तः उत्तमम्. इदानीम् एकः चाटुश्लोकः अस्ति. चाटुश्लोकः इत्युक्ते हास्यार्थं ये श्लोकाः भवन्ति, नाम यस्य श्लोकस्य श्रवणेन आनन्दः भवति, नाम हासः भवति, परिहासः. उपहासः इति नास्ति, परिहासः. तद्भवति चाटुश्लोकः. उदाहरणं पश्यन्तु. अहं च त्वं च राजेन्द्र लोकनाथा उभावपि. एकः भिक्षुकः महाराजस्य समीपं गतवान्. महाराजं पृच्छति, हे राजेन्द्र, हे राजा, राजन्, भवानपि लोकनाथः अस्ति, अहमपि लोकनाथः अस्ति. आवां द्वौ अपि लोकनाथौ, उभावपि लोकनाथौ इति. लोकनाथः इत्युक्ते लोके प्रसिद्धमस्ति राजा इति. किन्तु समासभेदेन राजा इत्यपि अर्थः अस्ति, द्वितीयः अपि अर्थः अस्ति. यथा भवान् षष्ठी तत्पुरुषः अस्ति, लोकस्य नाथः भवान् लोकनाथः. एतस्य सम्पूर्णस्य लोकस्य भवान् राजा अस्ति, लोकनाथः अस्ति. किन्तु अहं बहुव्रीहिः अस्मि. बहुव्रीहिः इत्युक्ते अन्यपदार्थप्रधानः. लोकः एव नाथः यस्य सः लोकनाथः. ఈ లోకమే ఎవరికి ప్రభువో ఇత్యుక్తే ఏతస్య లోకस्य కారణేన ఏతస్య జీవనం చలతి. ఏతస్య ప్రభుः सम्पूर्णलोकः. नाम यस्य यस्य गृहं गच्छति तत्र विद्यमानः एतस्य नाथः भवति. सर्वेपि एतस्य नाथाः सन्ति. వాళ్ళు లేనప్పుడు ఇతని జీవనం ఉండదు. अतः बहुव्रीहि समासः अहमस्मि. भिक्षुकः वदति, भवान् षष्ठी तत्पुरुषः अस्ति, लोकस्य नाथः भवान् अस्ति, लोकः एव नाथः अस्मि अहम्. अतः द्वावपि लोकनाथौ स्वः इति वदति. तदेव लिखितमस्ति. कश्चन याचकः महाराजम् उद्दिश्य वदति, हे महाराजा, भवान् लोकनाथः, अहम् अपि लोकनाथः, परन्तु भवान् लोकस्य नाथः. षष्ठी तत्पुरुषसमासः. भवतः विषये लोकनाथः इत्यत्र षष्ठी तत्पुरुषसमासः. अहं तु लोकः नाथः यस्य सः लोकनाथः, तन्नाम लोकः एव मम स्वामी अस्ति. अतः मद्विषये लोकनाथः इत्यत्र बहुव्रीहि समासः स्वीकरणीयः इति. तत्र किं वदामः, व्यङ्ग्यः अथवा हास्यरसः अत्र भवति. एतस्य स्मरणेन आनन्दः जायते. भावम् अवगतवन्तः? आं महोदय. एतादृशश्लोकाः बहवः लोके सन्ति. इदानीम् अद्यतनपाठः अस्ति शानच् इति प्रत्ययः, किन्तु कर्मणि शानच् इति पाठः. पाठस्य नाम पश्यन्तु सर्वेपि. बाणभूषणसंवादः इति. बाणः भूषणः अनयोः संवादः बाणभूषणसंवादः इति पाठस्य विग्रहवाक्यं. कति समासाः सन्ति अत्र? समासद्वयमस्ति. प्रथमं द्वन्द्वसमासः. बाणः च
फस्ट् द्विषष्टि सेकेण्ड् द्विषष्टि म्यूट् कुर्वन्तु अहं वदामि बाणः च भूषणः भूषणश्च म्यूट् कुर्वन्तु इति अहं प्रार्थनां कृतवान् बाणः च भूषणः च बाणभूषणौ द्वन्द्वसमासः बाणभूषणयोः संवादः बाणभूषणसंवादः इति षष्ठीतत्पुरुषसमासः बाणभूषणुलयोक्क संवादम् इत्युक्ते प्रथमं द्वन्द्वसमासः अनन्तरं षष्ठीतत्पुरुषसमासः च भवति। अत्र शत्रुप्रत्ययं वयं पठितवन्तः शानच् प्रत्ययं च पठितवन्तः। संक्षेपेण किञ्चित् वृत्तं वदामि। शत्रुप्रत्ययः लट् वर्तमानार्थं बोधयति, शानच् प्रत्ययः अपि वर्तमानार्थं बोधयति। गच्छन् रामः गच्छन् लोकं पश्यति, रामः लङ्कां गच्छन् समुद्रलङ्घनं कृतवान्, आञ्जनेयः लङ्कां गच्छन् समुद्रोल्लङ्घनं कृतवान् इत्यादीनि उदाहरणानि। शानच् प्रत्ययः अपि वर्तमानार्थं बोधयति। यथा वर्तमानः कालः, एषः वर्धमानः बालः, ఎదుగుతున్నటువంటి బాలుడు इति। किन्तु तत्र वयं सम्भाषणज्ञानार्थं किं वदामः, एकः एव कर्ता समानसमयक्रियाद्वयं करोति तर्हि एकस्य क्रियापदस्य शत्रु भवति। सः गच्छति पश्यति अपि, अतः गच्छन् पश्यति पश्यन् गच्छति इति। शानच् प्रत्ययस्यापि तथैव वदामः, एकः एव कर्ता क्रियाद्वयं करोति। पूर्वक्रिया यदि एकं क्रियापदम् आत्मनेपदी धातुः तर्हि शानच् प्रत्ययः इति वयं जानीमः। यथा బాలకः ఏధవానः अस्ति, పెరుగుతున్నటువంటి బాలుడు इति। ఏమేవ దదానः రాజా పుణ్యం ప్రాప్నోతి, దానము ఇస్తున్నటువంటి రాజు కీర్తిని పొందుతాడు। దదానः రాజా, इदानीम् अत्र ददाति इति धातुः उभयपदी अस्ति, अतः ददानः इति अहं प्रयोगं कृतवान्। एवमेव वर्तमानः वर्धमानः एधमानः ददानः कुर्वाणः एतानि पदानि आत्मनेपदीरूपस्य शानच् इति स्पष्टम्। अत्र कस्यापि सन्देहः अस्ति? एतद्वयं वयं पूर्वं पठितवन्तः खलु, शत्रुशानच्। अत्र कस्यापि स्मरणे यदि कष्टमस्ति एकवारं पृच्छन्तु, शत्रुशानच्। किन्तु इदानीं प्रश्नः भवति, सन्देहः अस्ति वा कस्यापि? अत्र असमापकक्रिया वा नो चेत् एतत् कार्यं क्रिया कृत्वा प्रेजेण्ट् कण्टिन्यूस् टेन्स् वा महोदय? असमापकक्रिया न भवति, एतत् विशेषणं भवति कर्तृपदस्य। उदाहरणार्थं वृक्षः अस्ति, अस्ति इति क्रियापदं, तस्य विशेषणमस्ति ఏధత్వం, పెరగడం అనేటువంటి దాని యొక్క విశేషణం। తరి కిం భవతి, ఏధమానః వృక్షः। అసమాపక క్రియ అంటే వెళ్ళి చూశాడు, వెళ్ళిన తర్వాత ఇంకో పని చేశాడు, తిని కూర్చున్నాడు, తిన్న తర్వాత ఇంకో పని చేశాడు, అది అసమాపక క్రియ। తిని విని చూసి ఇవన్నీ కూడా అసమాపక క్రియలు అంటాము। ఇది విశేషణం అవుతుంది కర్తృపదానికి। పెరుగుతున్నటువంటి పిల్లాడు, వెళుతూ చూస్తున్నాడు అని కూడా చెప్పొచ్చు, వెళుతున్నటువంటి బాలకుడు అని కూడా చెప్పొచ్చు। ఎందుకనంటే అతను దారిలో వెళుతూ సౌందర్య ప్రకృతిని చూస్తున్నాడు, అత్ర ద్వయం భవతి। వెళుతూ చూస్తున్నాడు అనే అర్థాన్ని తీసుకోవచ్చు, అంటే కంటిన్యూస్ టెన్స్, ప్రజెంట్ కంటిన్యూస్ టెన్స్ అనే ఒక అర్థము। బాలకుడు వెళుతున్నటువంటి బాలకుడు, అతన్ని నేను చూశాను, ఇటువంటి అప్పుడు ఏమవుతుంది, బాలకుడికి అది విశేషణం అవుతుంది। ఏం భావద్వయం స్వీక్రియతే, అసమాపక క్రియ అత్ర న। అసమాపక క్రియ ఇత్యుక్తే త్వా తుముల్ ల్యప్, చేయడానికి
స్కూల్కి వెళ్తున్నాను, చేయడం కోసము ఏం చేస్తున్నావు, రెండో ఒక క్రియ ఉంటుంది కాబట్టి త్వా తుముల్ లెప్పు అసమాపక క్రియలు. శత్రు శానచ్ విశేషణాలు కానీ ప్రజెంట్ కంటిన్యూస్ టెన్స్ అని కానీ తీసుకోవాలి అర్థం. స్పష్టం వా? స్పష్టమే భగిని? एवमर्थः अस्ति. इदानीं मम प्रश्नः अस्ति, शत्रुशानच् विषये कस्यापि प्रश्नः अस्ति चेत् पृच्छन्तु. सामान्यशत्रुशानच्. शत्रुविषये स्पष्टं वदामि. परस्मै महोदय सामान्यविषये शत्रु అంటే ఏం మహోదయ? అర్థం కాలేదు, మీ ప్రశ్న అర్థం కాలేదు నాకు. కాదు మహోదయ, సామాన్య శత్రువు అంటే కదా మహోదయ శానజనే, అది ఎట్లా అని అర్థం కాల, మీ ప్రశ్న అర్థం కాలేదు నాకు, ఇంకొకసారి అడగండి. సామాన్య శత్రు అని అని అంటే కదా మహోదయ, అది ఏమి అని అడిగింది మహోదయ అంతే. సామాన్యంగా శత్రు శానచ్ ప్రత్యయాల యొక్క పాఠాన్ని మనం గీతా సోపానం ద్వితీయ భాగంలో చదువుకున్నాము. జనరల్ రూల్స్ మనం చదువుకున్నాము. కాబట్టి చాలా కాలం అయింది కాబట్టి గుర్తు లేకపోతే అడగండి ప్రశ్నలు అని అన్నాను. ఇదానీ శత్రు ప్రత్యయ పరస్మైపది ధాతూనాం ఏవ భవతి ఇది వయం జాनीमः. शानच् प्रत्ययः आत्मनेपदी धातूनाम् एव भवति. तर्हि उभयपदी भवति चेत् किं भवति? धातुः उभयपदी किं भवति? द्वयमपि भवति. शत्रुप्रत्ययः अपि भवति, शानच् प्रत्ययः अपि भवति. यथा सेम रूल महोदय आत्मार्थे स्वार्थे न आत्मार्थे स्वार्थे इति प्रश्नः एव नास्ति. मम प्रश्नः अस्ति उभयपदी धातुः तत्र शत्रुप्रत्ययः वा शानच् प्रत्ययः वा? అదే ఆత్మార్థే శానచ్ ప్రత్యయ స్వార్థే శత్రు ప్రత్యయ అని అడుగుతున్నాను మిమ్మల్ని, అలా అవుతుందా అని. इदानीम् आत्मार्थं स्वार्थम् इति प्रश्नः नास्ति. मम प्रश्नं भवति, शृणोतु. प्रथमं धातुः उभयपदी भवति. ददाति दत्ते, करोति कुरुते, पचति पचते इति अस्ति धातुः. द्वयमपि अस्ति, उभयपदी इति वयं वदामः. मम प्रश्नः अस्ति तस्य धातोः शत्रुप्रत्ययं कुर्मः वा शानच् प्रत्ययं कुर्मः वा इति मम प्रश्नः. అంటే నేనేం చెప్తున్నానంటేనండి, ఎలా అయితే మనం ధాతువుని ఆత్మ అలా అంటే చెప్తున్నాను, ఆత్మార్థం స్వార్థం అనేది ఇక్కడ తీసుకోకండి, వదిలేసేయండి ఆ ప్రశ్న. నేను లేదని ఓకే, అది నేను మిమ్మల్ని అడుగుతున్నాను, అలా చెయ్యాలా ఎలా చేయాలి అని చెప్పి. అసలు ఆ ప్రశ్నే లేదు కదమ్మా, లేనప్పుడు మీరు ఎందుకు అది. సరే, అయితే ధాతువులు పరస్మైపది ఆత్మనేపది వ్యవస్థ ఎలా అంటే రూపాన్ని బట్టి. ఆత్మార్థం స్వార్థం అనేటువంటి వ్యవస్థ లేదు, స్పష్టంగా గుర్తుంచుకోండి అమ్మా. ఎందుకనంటే కరోతి ఉభయపది విషయాల్లో మీరు చెప్పచ్చు. ఏదైతే వృక్ష ఆత్మార్థంలోనే పెరుగుతుందా చెట్టు, పరోపకారానికి పెరుగుతుందా? నేను ఓన్లీ ఉభయపది గురించే చెప్తానండి, అవి రెండు కాదు మాట్లాడట్లేదు. మీరు ఇప్పుడు ఉభయపది గురించి అడిగారు కదా, ఎప్పుడు శానచ్ వస్తుంది ఉభయపదికి, ఎప్పుడు శత్రు వస్తుంది అని అంటే అప్పుడు ఉభయపది గురించే మాట్లాడతాను. వాటికి ఈ రూల్ అప్లై చేయదు, ఈ వీటికి అప్లై అవుతుందా, ఉభయపదికి ఎలాగైతే ధాతువులో సాధారణంగా అప్లై అవుతుందో ఇక్కడ కూడా అవుతుందా అని అడుగుతున్నాను. టైం వేస్ట్ చేస్తున్నారు, నేను చెప్పింది అర్థం సరే, సారీ అండి, సారీ, తప్పుగా అనుకోవద్దు. ఇప్పుడు ఉభయపది ధాతువులు ధాతు ఒకటే ధాతువు రెండు ఉంది, ఉభయపది ఉంది. అర్థం నేను అడగలేదు. పరస్మైపది ధాతు ఆత్మనేపది ధాతు ఉన్నప్పుడు శత్రు ప్రత్యయం చేస్తావు శానచ్ ప్రత్యయం చేస్తావని అడిగాను నేను. एतस्य उत्तरं किं? परस्मैपदी धातुः अपि अस्ति, उभयपदी धातुः अस्ति. तर्हि शत्रुप्रत्ययं कुर्मः वा शानच् प्रत्ययं कुर्मः वा? द्वयमपि कुर्मः इति नियमः. समाप्तं. एधते चेत् एधमानः इत्येव वक्तव्यं, शत्रु न करणीयं. गच्छति इत्युक्ते गच्छन् इति शत्रुप्रत्ययः एव करणीयः, शानच् न करणीयः. यदि करोति कुरुते उभयपदी अस्ति, कुर्वन् इत्यपि भवति, कुर्वाणः इत्यपि भवति. पचति पचते इति धातोः पचन् पचमानः इति उभयरूपं भवति इत्येव तात्पर्यम्. अतः शत्रुप्रत्ययः केवलं परस्मैपदी, शानच् प्रत्ययः केवलम् आत्मनेपदी. उभयपदी धातूनां शत्रुप्रत्ययः अपि भवति, शानच् प्रत्ययः अपि भवति इति व्यवस्था.
एतत् सर्वं वयं गीतासोपानद्वितीयभागे पठितवन्तः। इदानीम् एकं नूतनं विषयं पठामः। सः अस्ति रामः वनं गच्छति इति वाक्यं। रामः वनं गच्छति, रामेण वनं गम्यते इति प्रयोगः अस्ति। गम्यते इत्यत्र कः लकारः अस्ति? लट् लकारः। लट् लकारः एवं गम्यते इति आश्रित्य लट् लकारः, लिट् लकारः, लुट् लकारः, दशलकाराः अपि भवन्ति। यथा गम्यते, अनन्तरं अगम्यता, एवं दशलकारेषु तस्य रूपाणि, गम्यतां लोट् लकारः, एवं दशलकारेषु अपि रूपाणि भवन्ति। इदानीमस्ति परस्मैपदी धातुः एव कर्मणि प्रयोगे आत्मनेपदी रूपं प्राप्नोति। गम्यते इति आत्मनेपदी रूपमस्ति। दशलकाराः अपि सन्ति। पुनः स्मरन्तु, आत्मनेपदी यत् रूपमस्ति लट्लकारः तथैव अन्यलकाराः अपि सन्ति। वयं वर्तमानं पठितवन्तः, भूतकालं पठितवन्तः, लोट् पठितवन्तः, लृट् भविष्यत्कालं च पठितवन्तः। एवम् अन्यलकाराः अपि सन्ति इति अस्माभिः स्मर्तव्यं। तर्हि सः धातुः शुद्धपरस्मैपदी धातुः आत्मनेपदीरूपं प्राप्नोति। तत्र परस्मैपदीरूपं नास्ति। पुनः स्मरन्तु, गच्छति, गच्छतः, गच्छन्ति इत्यत्र परस्मैपदीरूपमस्ति। गम्यते, गम्येते, गम्यन्ते तत्र केवलम् आत्मनेपदीरूपमस्ति कर्मणि प्रयोगे। तर्हि यदि अहं चिन्तयामि अहं ग्रामं गच्छन्नस्मि, तर्हि तस्य वाक्यं किं भवति? मया ग्रामः गम्यते। सः ग्रामः अत्यन्तं सुन्दरः अस्ति इति चिन्तयन्तु। सः ग्रामः अत्यन्तं सुन्दरः अस्ति। तर्हि मया ग्रामः गम्यते, गम्यते इति क्रियापदं ग्रामं सूचयति, कर्मपदं सूचयति। ग्रामः गम्यते इत्यत्र गम्यते इति ग्रामं सूचयति, न तु कर्तारं। मया ग्रामः गम्यते। इदानीम् अत्र अहं गम्यते इत्यस्य विशेषणत्वं योजयितुम् इच्छामि। यथा गच्छन् बालकः सः, पठन् बालकः एषः इत्यवत् గ్రామస్య విశేషణం అహం యోజయామి. నేను ఏ ఊరికెళ్తే వెళుతూ ఉన్నానో ఆ ఊరు చాలా అందమైనది ఇది వాక్యం వక్తుమిచ్చామి. అహం వెళ్ళటం అనేటువంటి నా చేత ఏ ఊరైతే వెళ్ళబడుతోందో తత్ విశేషణం గ్రామస్య యోజయితుమిచ్చామి చేత్ గమ్యతే ఇది పరస్మైపది రూపం నాస్తి, ఆత్మనేపది రూపం. తర్హి తాదృశ సందర్భే శత్రుప్రత్యయः న కరణీయः. यद्यपि गच्छति इति परस्मैपदी रूपं, परस्मैपदी धातुः, किन्तु यदा कर्मणि कुर्मः तत् किं भवति? आत्मनेपदी धातुः भविष्यति. अतः आत्मनेपदी धातूनां शत्रुप्रत्ययः कदापि न भवति. तत्र शानच् प्रत्ययः करणीयः. तदेव कर्मणि शानच् इति वयं वदामः. इत्युक्ते शानच् कर्तरि शानच् अपि भवति, कर्मणि शानच् अपि भवति इति चिन्तयन्तु. वृक्षः वर्धते, वृक्षः वर्धमानः अस्ति, एतत् कर्तरि शानच्. सम्प्रति कालः वर्तमानकालस्य पाठः, सम्प्रति पाठः वर्तमानस्य पाठः. ఇప్పుడు మనం చదువుతున్నది వర్తమాన కాలానికి సంబంధించిన పాఠము ఇది చింతయంతు. తర్హి తత్ వర్తమాన ఇది కాలస్య అస్తి, కాలः వర్తతే इति कर्तरि शानच्. द्वितीयम् उदाहरणं पश्यामः. मया गम्यमानः ग्रामः अतीव सुन्दरः. मया ग्रामः गम्यते इत्यस्य खलु, तत् ग्रामस्य विशेषणरूपेण अहम् आदौ आनयामि. मया गम्यमानः ग्रामः अतीव सुन्दरः इति वाक्यं भवति. एवमेव अन्यानि उदाहरणानि वयं वदामः. मया सोमवासरे पाठ्यमानः, अथवा इदानीं मया पाठ्यमानः पाठः
बाणभूषणसंवादः। अहं बाणभूषणसंवादं पाठयन् अस्मि। शत्रु, कर्तरि शत्रु। मया पाठ्यमानः पाठः बाणभूषणसंवादः। कर्मणि शानच्। పఠతి అనే ధాతు పరస్మైపది ధాతు అయినా కూడా పాఠ్యతే అని కర్మని ప్రయోగం చేసినప్పుడు దాని ఆత్మనేపది రూపాన్ని పొందుతుంది కాబట్టి అక్కడ శత్రు ప్రత్యయం చేయడానికి వీల్లేదు. అక్కడ కర్మణి శానచ్ ప్రయోగం చేయాలి. ఇది వ్యవస్థ. తదద్య వయం పఠామः. ఇత్యుక్తే कर्मणि शानच् मध्ये प्रयोगः कर्मणि भवति. तत् पदं कर्म बोधयति, न तु कर्तारं. वर्धमानः वृक्षः, एधमानः बालकः, ददानः राजा इत्यादिषु शानच् रूपं कर्तृपदस्य विशेषणं भवति. इदानीं वयं यत् पठामः तत् कर्मपदस्य विशेषणं भवति. अवगतवन्तः? प्रथमं कर्तरितः शानस् कर्मणि आत्मनेपदी भवति महोदय. तदनन्तरं पुनः द्वितीयकार्यं तृतीयं चतुर्थम् इति चिन्तनं कुर्वन्तु. इदानीं वयं यत् पठामः शानच् प्रत्ययः द्विधा भवति. कर्तरि शानच्, कर्मणि शानच् इति. कर्तरि शानच् इत्युक्ते कर्तृपदं बोधयति. ఎవరైతే చేస్తూ ఉంటాడో, వెళుతూ ఉన్నాడు, చూస్తూ ఉన్నాడు, కూర్చు ఉన్నాడు ఇది కర్తృపదం బోధయతి. అద్య వయం యత్ పఠామः సహ కర్మణి శానచ్ కర్మార్థం బోధయతి. అంటే వాక్యం మొత్తం కర్మణి ప్రయోగంలో ఉంటుంది, కర్మపదాన్ని బోధిస్తూ ఉంటుంది. నా చేత వెళ్ళబడుతున్నటువంటి గ్రామము, నా చేత చేయబడుతున్నటువంటి పనులు ఇది కర్మార్థం బోధయతి ఇది. నియమాదికం పునః పఠామः. అతః యత్ కర్మణి శానచ్ అస్తి कर्मार्थं बोधयति इति सारः. इदानीम् अवगतवन्तः वा? प्रत्ययं पठामः पुनः, चिन्ता नास्ति. अतः यत्र यत्र शानच् अस्ति, शानच् अर्थद्वये भवति. कर्तरि अपि भवति, कर्मणि अपि भवति. अतः वर्तमानकालः इत्युक्ते कर्तरि. एधमानः बालः कर्तरि, बालः एधते. किन्तु मया क्रियमाणं कार्यं, क्रियमाणमिति पदं कार्यं बोधयति, न तु मां बोधयति. मया क्रियमाणं कार्यम् इत्यत्र मां न बोधयति, अपि तु कर्म बोधयति इति. तदेव अस्ति. प्रथमं श्लोकं पश्यन्तु. प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारविडु विमूढात्मा कर्ताहमिति मन्यते. क्रियमाणानि गुणैः क्रियमाणानि कर्माणि प्रकृतेः सन्ति. इदानीं यानि कर्माणि सन्ति, अहं दानं कृतवान्, अहम् एतं मारितवान्, अहम् एतत् पुण्यकर्मं कृतवान्, अहं कृतवान् इति अस्मान् बोधयन्ति. किन्तु वस्तुतः कानि कर्माणि कानि सन्ति? गुणैः क्रियमाणानि कार्याणि. अत्र गुणैः क्रियमाणानि इति कर्मार्थं बोधयति. कं बोधयति? कर्माणि, न तु कर्तारम्. आत्मानं वा रामं वा कृष्णं वा न बोधयति. कार्याणि, कार्यं सर्वदा किं भवति? कर्म भवति. अतः तत् कर्म बोधयति. अत्र कर्मणि शानच्. నా చేత గుణముల చేత చేయబడుతున్నటువంటి పనులన్నీ నేనే చేశాను అని భావిస్తూ ఉంటాడు. ఇక్కడ చేయబడుతున్నటువంటి పనులన్నీ ఇది చేసిన పనులన్నీ, చేయబడుతున్న పనులన్నీ అర్థంలో క్రియమాణాని ఇది భావः. ద్వితీయం కించిత్ ఉదాహరణం పశ్యామः चेत् किञ्चित् स्पष्टं भवति. न हन्यते हन्यमाने शरीरे. शत्रुणा शरीरम अथवा रामेण रावणः हन्यते. रामेण रावणः हन्यते. రాముని చేత రావణుడు చంపబడుచున్నాడు లేదా చంపబడ్డాడు ఇది. तत्र हन्यते इति कर्मणि प्रयोगः. अस्माकं शरीरे
आत्मापि भवति शरीरमपि भवति। कस्य मरणं हननं भवति इत्युक्ते शरीरस्य हननं भवति न तु आत्मनः इत्यर्थे न हन्यते, आत्मा न हन्यते। कस्मिन् शरीरे आत्मा न हन्यते तत् शरीरं कीदृशं? హన్యమానే, చంపబడుతున్నటువంటి. చంపుతున్నటువంటి ఇత్యుక్తే కర్త, చంపబడుతున్నటువంటి ఇత్యుక్తే కర్మ. న హన్యతే హన్యమానే శరీరే. అత్ర హన్యతే ఇతి కర్మణి ప్రయోగः. హన్యతే శానచ్ హన్యమానः క్రియమాణः ఇత్యాదీని రూపాణి. అత్ర హన్యమానः इति శరీరస్య విశేషణం కర్మ బోధయతి. अतः कर्मणि शानच्. बुद्धेर्भेदं धृतेश्चैव गुणस्तस्त्रिविधं शृणु प्रोच्यमानम् अशेषेण पृथक्त्वेन धनञ्जय. हे धनञ्जय, हे अर्जुन, मया उच्यमानं, वक्ति इति धातुः अस्ति खलु, वदति वदतः वदन्ति, वक्ति वक्तः वचन्ति इति रूपमस्ति, वच धातुः. तस्य कर्मणि रूपं किम्? उच्यते. मया अशेषेण सर्वम् उच्यते तत् शृणु. किं शृणु इति वदति? मया उच्यमानं प्रोच्यमानं सर्वं శ్రద్ధయా శృణు. నా చేత చెప్పబడుతున్నటువంటివన్నీ కూడా శ్రద్ధగా విను ఇత్యర్థే. ప్రోచ్యమానం కహ వదతి? కృష్ణः వదతి. किन्तु कृष्णः किं वदति? मया प्रोच्यमानं भवान् शृणु. अत्र मया इति कर्तृपदं तृतीयायामस्ति. यत् तत्त्वं वदति कृष्णः, तत् तत्त्वं చెప్పబడుతున్నటువంటి తత్వం. ప్రోచ్యమానం తత్వం శృణు ఇది తత్వస్య విశేషణమస్తి ప్రోచ్యమానం ఇది. एतदपि कर्मणि शानच्. एतेषु वाक्येषु स्थूलाक्षरैः मुद्रितेषु पदेषु कर्मणि शानच् प्रत्ययस्य प्रयोगः कृतः अस्ति. वयम् अधुना तस्य ज्ञानं प्राप्नुवाम. एतत् सम्भाषणं सावधानम् उच्चैः पठत. इदानीं वयं यत् पठिष्यामः अग्रे सोमवासरे मङ्गलवासरे अग्रे, तत्र कर्मणि शानच् विषये एव भवति. पदानि भवन्तः जागरूकतया पश्यन्तु. लिख्यते लिख्यमानं, लिख्यते लिख्यमानं, प्रतिपाद्यते చెప్పబడుతున్నది, प्रतिपाद्यमाना, एवं स्मरति स्मर्यते स्मर्यमाणा, क्रियते करोति क्रियते क्रियमाणे, कथयति किं कथयति कर्तरि, कथ्यते कर्मणि कथ्यमानं शानच्, निर्दिशति कर्तरि निर्दिश्यते कर्मणि निर्दिश्यमानं कर्मणि शानच्, सृजति कर्तरि सृज्यते कर्मणि सृज्यमानानि कर्मणि शानच्. एवं सर्वत्रापि सामान्यक्रियापदं यदा कर्मणि प्रयुज्यते आत्मनेपदी रूपं भवति. तत्र शत्रु अर्थ एव शानच् अपि भवति, किन्तु कर्मणि शानच् कर्मपदं बोधयति, कर्तरि शानच् कर्तारं बोधयति इति व्यवस्था. एतत् कथामुखेन वयं सर्वविधनियमान् पुनः पठिष्यामः. अत्र कस्यापि सन्देहः अस्ति? మహోదయ నమస్తే. ఇప్పుడు ఉచ్యమానః అన్న ప్రోచ్యమానః అన్న ఒకటే అర్థమా? ఉపసర్గ యోజిత. అక్కడ ఉచ్యమానం శృణు అన్న చోట 7 అక్షరాలు వచ్చినాయి కాబట్టి ప్రా అనేది ఉపసర్గ కలిపారు అంతే. సమాన అర్థం ఒకటే. కొన్ని చోట్ల ఉపసర్గ విశేషార్థాన్ని యాడ్ చేస్తుంది, లేని అర్థాన్ని తీసుకుని వస్తుంది, ఉన్న అర్థాన్ని అలాగే చెప్తుంది. ఉపసర్గ యొక్క ప్రయోజనాలు 3: లేని అర్థాన్ని చెప్పడం, ఉన్న అర్థాన్ని విశేషంగా చెప్పడం, విపరీతార్థం ఇటువంటి అర్థాన్ని తెలుపుతుంది. ఉపసర్గేణ ధాత్వర్థో బలాద్ అన్యత్ర నీయతే ప్రహారాహార సంహార విహార పరిహార. ఈ శ్లోకం చదివారు అందరూ? यदि नो चेत् सोमवासरे पुनः अग्रिमकक्षायाम् अहं पुनः सूचयिष्यामि. शनिवासरे प्रायः कक्षा स्वीकर्तुं न शक्यते. कृष्णाष्टमी अपि अस्ति, अहं ग्रामे भवामि. शनिवासरे प्रातः अहं सूचनां करोमि.
సర్వేషాం శక్యతే మహోదయ మాకు కోవిడ్ ఎగ్జామ్ కూడా ఉందండి, సెలవు ఇచ్చేయండి. अस्तु रविवासरे परीक्षां लिखन्तु. అదే అదే सोमवासरेपि कक्षां, यतः इदानीम् अस्माकं हस्ते अल्पः कालः अस्ति. अल्पः कालः बहुविघ्नता च इत्यपि अनुसारम् अस्माभिः पठनीयं चेत् इतोपि कति पुटानि सन्ति एकवारं पश्यन्तु. महोदय सेप्टेम्बर् मासस्य अन्तिमवारं परीक्षा लेखिष्यं महोदय. सः प्रान्तस्य निर्णयः, पृथक् पृथक् न भवति. तावता समाप्यते, धैर्येण भवन्तः लेखितुं शक्नुवन्ति. तस्मिन् विषये चिन्ता न कुर्वन्तु. महोदय सेप्टेम्बर् कोन वारं పెట్టండి महोदय एग्जाम्. न तत् निर्णयः जातः अस्ति. अन्यत्र सर्वत्रापि व्यवस्था जायमाना. अस्माभिः 198 पठनीयं, एतावता 150 पठितवन्तः खलु. 148 इदानीं भविष्यति, समाप्यते, चिन्ता नास्ति. अग्रिमपाठः మీరు పూర్తి చేస్తారు మహోదయ. మేము ప్రిపేర్ అవడానికి చదువుకోవాలి కదా గురుగారు. एकवारम् अहं पाठयामि इत्यस्य अर्थः कः? पाठयति इति धातोः अर्थं जानन्ति वा सर्वेपि? आं महोदय. कः अर्थः? परन्तु पुनः ఏమంటారు రటనాభ్యాసం కరణీయం ఖలు మహోదయ. पाठयति इति शब्दस्य अर्थः कः? చదివించడం. पठधातोः निच्. भवन्तः पठितुं समर्थाः यथा भवन्ति तथा मया कार्यं करणीयं. तदहं करिष्यामि, चिन्तां न कुर्वन्तु. अस्माभिः अग्रिमसप्ताहतः अहं यावत् शक्ति प्रतिदिनं कक्षां स्वीकर्तुं प्रयत्नं करिष्यामि. अस्तु, किञ्चित् प्रतिदिनम् इत्युक्ते प्रतिदिनं न स्वीकरोमि. सप्ताहे कक्षा चतुष्टयं स्वीकर्तुं प्रयत्नं कुर्मः. भवतां परीक्षां सिद्धता मम उत्तरदायित्वं, चिन्तां न कुर्वन्तु. మహోదయ చిన్న సంశయం ఉంది, అడగచ్చండి? ఇప్పుడు కర్తరి చానచ్కి కర్మణి సానచ్కి రూపం ఒకలాగే ఉంటుంది కదండి. వందమానః యకారం వస్తుంది, వంద్యమానః. ఓకే. అది కూడా ఎక్కడ? ఆత్మనేపథ్య ధాతువుల్లోనే. పరస్మై ధాతువు అసలు చానచ్ ప్రత్యయమే లేదు కదా. అవును. గచ్చతి, గచ్చని, అక్కడ పోతుంది. గమ్యతే, గమ్యమానః. కాబట్టి మకారము అకారము కొన్ని చోట్ల మ్యూట్ కरो. तदपि म्यूट कुर्वन्तु कृपया. ధన్యవాదాలు. కొన్ని చోట్ల మకారం వస్తుంది, కొన్ని చోట్ల మకారం రాదు. అది నియమం మీరు చదివే ఉంటారు. ఏధమానః, వంద్యమానः. దదాతి इत्यस्य किं रूपं भवति? दयानः. मकारः तत्र न भवति. एतत् नियमं भवन्तः गीतासोपाने पश्यन्तु. अग्रिमसप्ताहं पुनः सूचयिष्यामि. सः नियमः अस्ति एव तत्र. कुत्रचित् मकारः भवति, कुत्रचित् मकारः न भवति. सः सर्वत्र समानः. कर्मणि वा कर्तरि वा समानः नियमः अस्ति. इदानीं वयम् अत्र कक्षां समापयामः. पुनः अग्रिमकक्षा अस्माकं सोमवासरे प्रायः भविष्यति. सिद्धाः भवन्तु, नो चेत् मङ्गलवासरे तु अस्ति एव. మహోదయ, అంటే ఇప్పుడు ఇవన్నీ కూడా మనకి ఎలాగైతే కర్మణిలో ఓన్లీ ఆత్మనేపది రూపాలు ఉంటాయో ఇక్కడ ఓన్లీ షానచ్ ఉంటుంది. అండ్ ఆత్మనేపది రూపం బేస్ ఎక్కువగా క్లోజ్ గా ఉంటుంది. సత్యం. అంతే. పఠ్యతే తే నిష్కాసనీయం, మానా యోజనీయం సర్వత్ర. कर्मणि रूपं स्मरामः वर्तमानकाले. तत्र ते प्रत्ययः निष्कासनीयः. अनन्तरं मान, सर्वत्र माना भवति कर्मणि. यतः पठ्यते, उच्यते, सर्वत्र अकारः अस्ति. तेतः पूर्वम् अकारः अस्ति चेत् मकारः भवति. शुद्धधातुవుల్లో మాత్రమే దదాతి, కరోతి, శక్నోతి అనే చోట ఆ కన్నా భిన్నమైన రూపం ఉంటుంది. కర్మణిలో అన్ని చోట్ల యా యా అని వస్తుంది కాబట్టి అక్కడ కంపల్సరీగా మాన అని మాత్రమే ఉంటుంది. ఆన అనేటువంటి సమస్య లేదు. అది కర్తరి శానచ్చులో. కర్మణి శానచ్చులో అన్ని చోట్ల మాన అని వస్తుంది. తత్సర్వం వయం అగ్రిమకక్షాయాం పునః పఠామः. సర్వే భవంతు సుఖినః, సర్వే సంతు నిరామయాః, సర్వే భద్రాణి పశ్యంతు, మా కశ్చిత్ దుఃఖభాగ్ భవేత్. ఓం శాంతి శాంతి శాంతి. ఇదాनीं पृच्छन्ति इति प्रश्नाः सन्ति.